श्लोक 1। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि। वृंदावन विहारं तं श्रीकृष्णं हृदि चिन्तये। वृंदावन विहारं तं श्रीकृष्णं हृदि चिन्तये। श्लोक 2। लिखामि सहजानंद स्वामी सर्वान् निजाश्रितान्। लिखामि सहजानंद स्वामी सर्वान् निजाश्रितान्। नानादेशस्थितान् शिक्षा पत्रीं वृत्तालय स्थितः। नानादेशस्थितान् शिक्षा पत्रीं वृत्तालय स्थितः। श्लोक 3। भ्रात्रो राम प्रतापेच्छा रामयोर्धर्म जन्मनोः। भ्रात्रो राम प्रतापेच्छा रामयोर्धर्म जन्मनोः। यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। श्लोक 4। मुकुंदानंद मुख्याश्च नैष्ठिका ब्रह्मचारिण। मुकुंदानंद मुख्याश्च नैष्ठिका ब्रह्मचारिण। गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयाः। गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयाः। श्लोक 5। सधवा विधवा योषा याश्च मच्छिष्यतां गताः। सधवा विधवा योषा याश्च मच्छिष्यतां गताः। मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि। मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि। श्लोक 6। स्वधर्मरक्षिका मे तैः सर्वैर्वाच्या सदाशिषः। स्वधर्मरक्षिका मे तैः सर्वैर्वाच्या सदाशिषः। श्रीमन्नारायणस्मृत्या सहिता शास्त्रसम्मताः। श्रीमन्नारायणस्मृत्या सहिता शास्त्रसम्मताः। श्लोक 7। एकाग्रेणैव मनसा पत्रिलेख सहेतुक। एकाग्रेणैव मनसा पत्रिलेख सहेतुक। अवधार्योऽयमखिलैः सर्वजीवहितावहः। अवधार्योऽयमखिलैः सर्वजीवहितावहः। श्लोक 8। ये पालयन्ति मनुजाः सच्छास्त्र प्रतिपादितान्। ये पालयन्ति मनुजाः सच्छास्त्र प्रतिपादितान्। सदाचारान् सदा तेत्र परत्र च महासुखाः। सदाचारान् सदा तेत्र परत्र च महासुखाः। श्लोक 9। तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः। तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः। त इहामुत्र च महत् लभन्ते कष्टमेव हि। त इहामुत्र च महत् लभन्ते कष्टमेव हि। श्लोक 10। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः। प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। श्लोक 11। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। सूक्ष्मयूका मत्कुणादेरपि बुद्ध्या कदाचन। सूक्ष्मयूका मत्कुणादेरपि बुद्ध्या कदाचन। श्लोक 12। देवता पितृयागार्थमप्यजादेश्च हिंसनम्। देवता पितृयागार्थमप्यजादेश्च हिंसनम्। न कर्तव्यमहिंसैव धर्म प्रोक्तोऽस्ति यन्महान्। न कर्तव्यमहिंसैव धर्म प्रोक्तोऽस्ति यन्महान्। श्लोक 13। स्त्रिया धनस्य वा प्राप्ते साम्राज्यस्यापि वा क्वचित्। स्त्रिया धनस्य वा प्राप्ते साम्राज्यस्यापि वा क्वचित्। मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। श्लोक 14। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना। अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना। श्लोक 15। न भक्षं सर्वथा मांसं यज्ञशिष्टमपि क्वचित्। न भक्षं सर्वथा मांसं यज्ञशिष्टमपि क्वचित्। न पेयं च सुरामद्यमपि देव निवेदितम्।
न पेयं च सुरामद्यमपि देवनिवेदितम्। श्लोक 16। अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अंगच्छेदो न कर्तव्य शस्त्राद्यैश्च क्रुधापि वा अंगच्छेदो न कर्तव्य शस्त्राद्यैश्च क्रुधापि वा। श्लोक 17। स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् सस्वामि काष्ठपुष्पादि न ग्राह्यं तदनाज्ञया सस्वामि काष्ठपुष्पादि न ग्राह्यं तदनाज्ञया। श्लोक 18। व्यभिचारो न कर्तव्य पुंभिः स्त्रीभिश्च मां श्रितैः व्यभिचारो न कर्तव्य पुंभिः स्त्रीभिश्च मां श्रितैः द्युतादिव्यसनं त्याज्यं नात्यं भंगादिमादकम् द्युतादिव्यसनं त्याज्यं नात्यं भंगादिमादकम्। श्लोक 19। अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न जगन्नाथपुरं हित्वा ग्राह्यं कृष्णप्रसाद्यपि जगन्नाथपुरं हित्वा ग्राह्यं कृष्णप्रसाद्यपि। श्लोक 20। मिथ्यापवादः कस्मिंश्चित् अपि स्वार्थस्य सिद्धये मिथ्यापवादः कस्मिंश्चित् अपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीयाः कदाचन नारोप्यो नापशब्दाश्च भाषणीयाः कदाचन। श्लोक 21। देवतातीर्थविप्राणां साध्वीनां च सतामपि देवतातीर्थविप्राणां साध्वीनां च सतामपि वेदानां च न कर्तव्या निन्दाश्रव्या न च क्वचित् वेदानां च न कर्तव्या निन्दाश्रव्या न च क्वचित्। श्लोक 22। देवतायै भवेद्यस्ये सुरामांसनिवेदनम् देवतायै भवेद्यस्ये सुरामांसनिवेदनम् यत्पुरोजादिहिंसा च न भक्षं तन्निवेदितम् यत्पुरोजादिहिंसा च न भक्षं तन्निवेदितम्। श्लोक 23। दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्देव दर्शनं कार्यमादरात् प्रणम्यतानि तद्देव दर्शनं कार्यमादरात्। श्लोक 24। स्ववर्णाश्रमधर्मो यः स हातव्यो न केनचित् स्ववर्णाश्रमधर्मो यः स हातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः परधर्मो न चाचर्यो न च पाखण्डकल्पितः। श्लोक 25। कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात् तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः स्यात् तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः। श्लोक 26। स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्चाग्राह्या न कस्यचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्चाग्राह्या न कस्यचित्। श्लोक 27। चौरपापी व्यसनीनां संगपाखण्डिनां तथा चौरपापी व्यसनीनां संगपाखण्डिनां तथा कामिनां च न कर्तव्यो जनवञ्चन कर्मणाम् कामिनां च न कर्तव्यो जनवञ्चन कर्मणाम्। श्लोक 28। भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभाः भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमाना स्युः कार्यस्तेषां न संगमः पापे प्रवर्तमाना स्युः कार्यस्तेषां न संगमः। श्लोक 29। कृष्ण कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृष्ण कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात् तानि शास्त्राणि न मान्यानि कदाचन
कृतं स्यात् तानि शास्त्राणि न मान्यानि कदाचन। श्लोक 30। अगालितं न पातव्यं पानीयं च पयस्तथा। अगालितं न पातव्यं पानीयं च पयस्तथा। स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा। स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा। श्लोक 31। यदौषधं च सूर्या सम्पृक्तं पललेन वा। यदौषधं च सूर्या सम्पृक्तं पललेन वा। अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्क्वचित्। अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्क्वचित्। श्लोक 32। स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन। स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन। मलमूत्रोत्सर्जनं च न कार्यं स्ठीवनं तथा। मलमूत्रोत्सर्जनं च न कार्यं स्ठीवनं तथा। श्लोक 33। अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च। अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च। स्थाने सस्वामिके वास कार्यो पृष्ट्वा न तत्पतिम्। स्थाने सस्वामिके वास कार्यो पृष्ट्वा न तत्पतिम्। श्लोक 34। ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः। ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः। न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः। न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः। श्लोक 35। अपमानो न कर्तव्यो गुरूणां च वरीयसाम्। अपमानो न कर्तव्यो गुरूणां च वरीयसां। लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां। लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां। श्लोक 36। कार्यं न सहसा किंचित् कार्यो धर्मस्तु सत्वरम्। कार्यं न सहसा किंचित् कार्यो धर्मस्तु सत्वरम्। पाठनीयाधीतविद्या कार्यसङ्गोन्वहं सताम्। पाठनीयाधीतविद्या कार्यसङ्गोन्वहं सताम्। श्लोक 37। गुरुदेव नृपेक्षार्थं न गम्यं रिक्तपाणिभिः। गुरुदेव नृपेक्षार्थं न गम्यं रिक्तपाणिभिः। विश्वासघातो नो कार्य स्वश्लाघा स्वमुखेन च। विश्वासघातो नो कार्य स्वश्लाघा स्वमुखेन च। श्लोक 38। यस्मिन् परिहितेऽपि स्युर्दृश्यान्यङ्गानि चात्मनः। यस्मिन् परिहितेऽपि स्युर्दृश्यान्यङ्गानि चात्मनः। तद्दुष्यं वसनं नैव परिधार्यं मदाश्रितैः। तद्दुष्यं वसनं नैव परिधार्यं मदाश्रितैः। श्लोक 39। धर्मेण रहिता कृष्ण भक्ति कार्या न सर्वथा। धर्मेण रहिता कृष्ण भक्ति कार्या न सर्वथा। अग्ननिंदा भयान्नैव त्याज्यं श्रीकृष्ण सेवनम्। अग्ननिंदा भयान्नैव त्याज्यं श्रीकृष्ण सेवनम्। श्लोक 40। उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः। उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः। पुंभिः स्पृश्या नवनीतास्तत्र ताभिश्च पुरुषाः। पुंभिः स्पृश्या नवनीतास्तत्र ताभिश्च पुरुषाः। श्लोक 41। कृष्णदीक्षां गुरोः प्राप्तैस्तुलसी मालिके गले। कृष्णदीक्षां गुरोः प्राप्तैस्तुलसी मालिके गले। धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः। धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः। श्लोक 42। तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः। तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः। कार्यं पूजावशिष्टेन केशरादियुतेन च। कार्यं पूजावशिष्टेन केशरादियुतेन च। श्लोक 43। तन्मध्य एव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रक। तन्मध्य एव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रक। कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मी प्रसादिना।
कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मी प्रसादिना। श्लोक 44। सच्छुद्रा कृष्ण भक्ता ये तैस्तु मालोर्ध्व पुण्ड्रके। सच्छुद्रा कृष्ण भक्ता ये तैस्तु मालोर्ध्व पुण्ड्रके। द्विजातिवद्धारणीये निज धर्मेषु संस्थितैः। द्विजातिवद्धारणीये निज धर्मेषु संस्थितैः। श्लोक 45। भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे। भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे। धार्ये कंठे ललाटेथ कार्य केवल चंद्रक। धार्ये कंठे ललाटेथ कार्य केवल चंद्रक। श्लोक 46। त्रिपुंड्र रुद्राक्ष धृतिर येषां स्यात् स्वकुलागता। त्रिपुंड्र रुद्राक्ष धृतिर येषां स्यात् स्वकुलागता। तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः। तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः। श्लोक 47। ऐकात्म्यमेव विज्ञेयं नारायण महेशयोः। ऐकात्म्यमेव विज्ञेयं नारायण महेशयोः। उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात्। उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात्। श्लोक 48। शास्त्रोक्तापद्धर्मो यः स त्वल्पापदिकर्हिचित्। शास्त्रोक्तापद्धर्मो यः स त्वल्पापदिकर्हिचित्। मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः। मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः। श्लोक 49। प्रत्यहं तो प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः। प्रत्यहं तो प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः। विधाय कृष्णस्मरणं कार्यशौचविधिस्ततः। विधाय कृष्णस्मरणं कार्यशौचविधिस्ततः। श्लोक 50। उपविश्येव चैकत्र कर्तव्यं दन्तधावनम्। उपविश्येव चैकत्र कर्तव्यं दन्तधावनम्। स्नात्वा शुच्यम्बुनाधौ ते परिधार्ये च वाससि। स्नात्वा शुच्यम्बुनाधौ ते परिधार्ये च वाससि। श्लोक 51। उपविश्य ततः शुद्ध आसने शुचिभूतले। उपविश्य ततः शुद्ध आसने शुचिभूतले। असंकीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखम्। असंकीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखम्। श्लोक 52। कर्तव्यमूर्ध्वपुण्ड्रं च पुंभिरेव सचन्द्रकम्। कर्तव्यमूर्ध्वपुण्ड्रं च पुंभिरेव सचन्द्रकम्। कार्यसधवनारीभिर्भाले कुङ्कुमचन्द्रकः। कार्यसधवनारीभिर्भाले कुङ्कुमचन्द्रकः। श्लोक 53। पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया। पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया। मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः। मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः। श्लोक 54। प्रणम्य राधा कृष्णस्य लेख्यार्चां तत आदरात्। प्रणम्य राधा कृष्णस्य लेख्यार्चां तत आदरात्। शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम्। शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम्। श्लोक 55। ये त्वम्बरीष्वद्भक्ता स्युरिहात्मनिवेदिनः। ये त्वम्बरीष्वद्भक्ता स्युरिहात्मनिवेदिनः। तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै। तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै। श्लोक 56। शैलिवा धातुजा मूर्ति शालग्रामोर्चयेव तैः। शैलिवा धातुजा मूर्ति शालग्रामोर्चयेव तैः। द्रव्यैर्यथाप्तैः कृष्णस्य जप्योथाष्टाक्षरो मनुः। द्रव्यैर्यथाप्तैः कृष्णस्य जप्योथाष्टाक्षरो मनुः। श्लोक 57। स्तोत्रादेरथ कृष्णस्य पाठकार्य स्वशक्तितः। स्तोत्रादेरथ कृष्णस्य पाठकार्य स्वशक्तितः। तथा नधीत गिर्वाणैः
कार्यं तन्नाम कीर्तनम् तथा नधीत गीर्वाणैः कार्यं तन्नाम कीर्तनम्। श्लोक 58। हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः कृष्णसेवा परैप्रीत्या भवितव्यं च तैः सदा कृष्णसेवा परैप्रीत्या भवितव्यं च तैः सदा। श्लोक 59। प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः। श्लोक 60। भक्तैरेतैस्तु कृष्णाया नर्पितं वार्यपि क्वचित् भक्तैरेतैस्तु कृष्णाया नर्पितं वार्यपि क्वचित् न पेयं नैव भक्षं च पत्रकन्दफलाद्यपि न पेयं नैव भक्षं च पत्रकन्दफलाद्यपि। श्लोक 61। सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम् भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम्। श्लोक 62। आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम् आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम् कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत् कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत्। श्लोक 63। भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम् भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम् नाम संकीर्तनं कार्यं तत्रोच्चैराधिकापतेः नाम संकीर्तनं कार्यं तत्रोच्चैराधिकापतेः। श्लोक 64। कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे। श्लोक 65। प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति। श्लोक 66। यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि योजनीयो विचार्यैव नान्यथा तु कदाचन योजनीयो विचार्यैव नान्यथा तु कदाचन। श्लोक 67। अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः संभावनीया सततं यथा योग्यं यथा धनम् संभावनीया सततं यथा योग्यं यथा धनम्। श्लोक 68। यादृग्गुणो यः पुरुषः तादृशावचनेन स यादृग्गुणो यः पुरुषः तादृशावचनेन स देशकालानुसारेण भाषणीयो न चान्यथा देशकालानुसारेण भाषणीयो न चान्यथा। श्लोक 69। गुरुभूपाल वशिष्ठ त्यागी विद्वत् तपस्विनाम् गुरुभूपाल वशिष्ठ त्यागी विद्वत् तपस्विनाम् अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः। श्लोक 70। नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके उपवेश्यं सभायां च जानुबद्ध्वा न वाससा उपवेश्यं सभायां च जानुबद्ध्वा न वाससा। श्लोक 71। विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः। श्लोक 72। तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात्
तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। श्लोक 73। अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि आचर्यं तर्हि तन्नैव धर्म सर्वार्थदोस्तिः आचर्यं तर्हि तन्नैव धर्म सर्वार्थदोस्तिः। श्लोक 74। पूर्वैर्महद्भिरपि यद् अधर्माचरणं क्वचित् पूर्वैर्महद्भिरपि यद् अधर्माचरणं क्वचित् कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः। श्लोक 75। गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् समदृष्ट्या न कार्यश्च यथार्हार्चा व्यतिक्रमः समदृष्ट्या न कार्यश्च यथार्हार्चा व्यतिक्रमः। श्लोक 76। विशेषनियमोधार्यश्चातुर्मास्येऽखिलैरपि विशेषनियमोधार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि स त्वशक्तैस्तु मानवैः एकस्मिन् श्रावणे मासि स त्वशक्तैस्तु मानवैः। श्लोक 77। विष्णो कथाया श्रवणं वाचनं गुणकीर्तनं विष्णो कथाया श्रवणं वाचनं गुणकीर्तनं महापूजा मंत्रजपः स्तोत्रपाठ प्रदक्षिणाः महापूजा मंत्रजपः स्तोत्रपाठ प्रदक्षिणाः। श्लोक 78। साष्टांग प्रणतिश्चेति नियमा उत्तमा मताः साष्टांग प्रणतिश्चेति नियमा उत्तमा मताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः। श्लोक 79। एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम्। श्लोक 80। उपवास दिने त्याज्या दिवा निद्रा प्रयत्नतः उपवास दिने त्याज्या दिवा निद्रा प्रयत्नतः उपवासस्तया नश्येन्मैथुनेनेव यनृणाम् उपवासस्तया नश्येन्मैथुनेनेव यनृणाम्। श्लोक 81। सर्ववैष्णवराजश्री वल्लभाचार्य नंदन सर्ववैष्णवराजश्री वल्लभाचार्य नंदन श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयम् श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयम्। श्लोक 82। कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि। श्लोक 83। कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथा विधि कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथा विधि सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः। श्लोक 84। विष्णु शिवो गणपति पार्वती च दिवाकरः विष्णु शिवो गणपति पार्वती च दिवाकरः एता पूज्यतया मान्या देवता पंचमामकैः एता पूज्यतया मान्या देवता पंचमामकैः। श्लोक 85। भूताद्युपद्रवे क्वापि वर्म नारायणात्मकम् भूताद्युपद्रवे क्वापि वर्म नारायणात्मकम् जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः। श्लोक 86। रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः
हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। श्लोक 87। जातायामथ तन्मुक्तो कृत्वा स्नानं सचेलकम् जातायामथ तन्मुक्तो कृत्वा स्नानं सचेलकम् देयं दानं गृही जनैः शक्त्यान्यस्त्वर्च ईश्वरः देयं दानं गृही जनैः शक्त्यान्यस्त्वर्च ईश्वरः। श्लोक 88। जन्माशोचं मृताशोचं स्वसंबंधानुसारतः जन्माशोचं मृताशोचं स्वसंबंधानुसारतः पालनीयं यथाशास्त्रं चातुर्वर्ण्यजनैर्मम पालनीयं यथाशास्त्रं चातुर्वर्ण्यजनैर्मम। श्लोक 89। भाव्यं शमदमक्षान्ते सन्तोषादिगुणान्वितैः भाव्यं शमदमक्षान्ते सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः। श्लोक 90। वैश्यैश्च कृषिवाणिज्य कुसीदमुखवृत्तिभिः वैश्यैश्च कृषिवाणिज्य कुसीदमुखवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः। श्लोक 91। संस्काराश्चान्निकं साद्धं यथा कालं यथा धनं संस्काराश्चान्निकं साद्धं यथा कालं यथा धनं स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः। श्लोक 92। अज्ञानाज्ञानतो वापि गुरु वा लघुपातकम् अज्ञानाज्ञानतो वापि गुरु वा लघुपातकम् क्वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः क्वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः। श्लोक 93। वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम् पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम्। श्लोक 94। तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता श्रीवासुदेव माहात्म्यं स्कान्दवैष्णवखण्डगम् श्रीवासुदेव माहात्म्यं स्कान्दवैष्णवखण्डगम्। श्लोक 95। धर्मशास्त्रान्तर्गता च याज्ञवल्क्य स्मृतिः धर्मशास्त्रान्तर्गता च याज्ञवल्क्य स्मृतिः एतान्यष्टममिष्टानि सत्शास्त्राणि भवन्ति एतान्यष्टममिष्टानि सत्शास्त्राणि भवन्ति। श्लोक 96। स्वहितेषुभिरेतानि मच्शिष्यैः सकलैरपि स्वहितेषुभिरेतानि मच्शिष्यैः सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः। श्लोक 97। तत्राचार व्यवहृति निष्कृतानां च निर्णये तत्राचार व्यवहृति निष्कृतानां च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृतिः ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृतिः। श्लोक 98। श्रीमद्भागवतस्येषु स्कन्धौ दशमपञ्चमौ श्रीमद्भागवतस्येषु स्कन्धौ दशमपञ्चमौ सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये। श्लोक 99। दशमः पंचमः स्कन्धो याज्ञवल्क्यस्य च स्मृतिः दशमः पंचमः स्कन्धो याज्ञवल्क्यस्य च स्मृतिः भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे। श्लोक 100। शारीरकाणां भगवद्गीतायाश्चावगम्यताम्
शारीरकाणां भगवद्गीतायाश्चावगम्यतां रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। श्लोक 101। एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः अत्युत्कर्षपराणि स्युः तथा भक्तिविरागयोः। श्लोक 102। मंतव्यानि प्रधानानि तान्येवेतरवाक्यतः मंतव्यानि प्रधानानि तान्येवेतरवाक्यतः धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रहः। श्लोक 103। धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादितः माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे माहात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे। श्लोक 104। वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु ज्ञानं च जीवमायेष रूपाणां सुष्ठुवेदनम् ज्ञानं च जीवमायेष रूपाणां सुष्ठुवेदनम्। श्लोक 105। हृत्स्थोणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम् हृत्स्थोणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलां तनुम् ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः। श्लोक 106। त्रिगुणात्मा तमः कृष्ण शक्तिर्देह तदीययोः त्रिगुणात्मा तमः कृष्ण शक्तिर्देह तदीययोः जीवस्य चाहं ममता हेतुर्मायावगम्यताम् जीवस्य चाहं ममता हेतुर्मायावगम्यताम्। श्लोक 107। हृदये जिह्वज्जीवे योऽन्तर्यामी तया स्थितः हृदये जिह्वज्जीवे योऽन्तर्यामी तया स्थितः ज्ञेय स्वतंत्र ईशोऽसौ सर्वकर्मफलप्रदः ज्ञेय स्वतंत्र ईशोऽसौ सर्वकर्मफलप्रदः। श्लोक 108। स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो नः सर्वाविर्भावकारणम् उपास्य इष्टदेवो नः सर्वाविर्भावकारणम्। श्लोक 109। स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः सहि रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः सहि। श्लोक 110। ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च बलभद्रादियोगेन तत्तन्नामोच्यते स च। श्लोक 111। एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित् एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित् क्वचित् तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः क्वचित् तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः। श्लोक 112। अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम् चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम्। श्लोक 113। तस्यैव सर्वथा भक्ति कर्तव्या मनुजैर्भुवि तस्यैव सर्वथा भक्ति कर्तव्या मनुजैर्भुवि निःश्रेयसकरं किञ्चित् ततोऽन्यन्येति दृश्यताम्
નિઃશ્રેયસકરમ કિંચિત તતોન્યન્યેતિ દૃશ્યતામ. શ્લોક 114. ગુણીનામ ગુણવત્તાયા જ્ઞેયમ હેતત પરમ ફલમ. ગુણીનામ ગુણવત્તાયા જ્ઞેયમ હેતત પરમ ફલમ. કૃષ્ણે ભક્તિશ્ચ સત્સંગો ન્યથા યાન્તિ વિદોપ્યધઃ. કૃષ્ણે ભક્તિશ્ચ સત્સંગો ન્યથા યાન્તિ વિદોપ્યધઃ. શ્લોક 115. કૃષ્ણસ્તદવતારાશ્ચ ધ્યેયાસ્તત્પ્રતિમાપી ચ. કૃષ્ણસ્તદવતારાશ્ચ ધ્યેયાસ્તત્પ્રતિમાપી ચ. ન તુ જીવાનુદેવાદ્યા ભક્તા બ્રહ્મવિદોપી ચ. ન તુ જીવાનુદેવાદ્યા ભક્તા બ્રહ્મવિદોપી ચ. શ્લોક 116. નિજાત્માનં બ્રહ્મરૂપં દેહત્રય વિલક્ષણમ. નિજાત્માનં બ્રહ્મરૂપં દેહત્રય વિલક્ષણમ. વિભાવ્ય તેન કર્તવ્યા ભક્તિ કૃષ્ણસ્ય સર્વદા. વિભાવ્ય તેન કર્તવ્યા ભક્તિ કૃષ્ણસ્ય સર્વદા. શ્લોક 117. શ્રવ્ય શ્રીમદ્ભાગવત દશમ સ્કંદ આદરાત. શ્રવ્ય શ્રીમદ્ભાગવત દશમ સ્કંદ આદરાત. પ્રત્યહં વા સકૃદ્વર્ષે વર્ષે વાચ્યોથ પંડિતૈઃ. પ્રત્યહં વા સકૃદ્વર્ષે વર્ષે વાચ્યોથ પંડિતૈઃ. શ્લોક 118. કારણીયા પુરશ્ચર્યા પુણ્યસ્થાનેસ્ય શક્તિતઃ. કારણીયા પુરશ્ચર્યા પુણ્યસ્થાનેસ્ય શક્તિતઃ. વિષ્ણુનામ સહસ્રાદેશ્ચાપી કાર્યેપ્સિત પ્રદા. વિષ્ણુનામ સહસ્રાદેશ્ચાપી કાર્યેપ્સિત પ્રદા. શ્લોક 119. દૈવ્યામાપદી કષ્ટાયામ માનુષ્યામ વા ગદાદિષુ. દૈવ્યામાપદી કષ્ટાયામ માનુષ્યામ વા ગદાદિષુ. યથા સ્વપર રક્ષા સ્યાત્ તથા વૃત્યમ ન ચાન્યથા. યથા સ્વપર રક્ષા સ્યાત્ તથા વૃત્યમ ન ચાન્યથા. શ્લોક 120. દેશકાલ વયોવિત્ત જાતિ શક્ત્યનુસારતઃ. દેશકાલ વયોવિત્ત જાતિ શક્ત્યનુસારતઃ. આચારો વ્યવહારશ્ચ નિષ્કૃતં ચાવધાર્યતામ. આચારો વ્યવહારશ્ચ નિષ્કૃતં ચાવધાર્યતામ. શ્લોક 121. મતં વિશિષ્ટાદ્વૈતં મે ગોલોકોધામ ચેપ્સિતમ. મતં વિશિષ્ટાદ્વૈતં મે ગોલોકોધામ ચેપ્સિતમ. તત્ર બ્રહ્માત્મના કૃષ્ણ સેવા મુક્તિશ્ચ ગમ્યતામ. તત્ર બ્રહ્માત્મના કૃષ્ણ સેવા મુક્તિશ્ચ ગમ્યતામ. શ્લોક 122. એતે સાધારણા ધર્મા પુંસાં સ્ત્રીણાં ચ સર્વતઃ. એતે સાધારણા ધર્મા પુંસાં સ્ત્રીણાં ચ સર્વતઃ. મદાશ્રિતાનાં કથિતા વિશેષા નથ કીર્તયે. મદાશ્રિતાનાં કથિતા વિશેષા નથ કીર્તયે. શ્લોક 123. મજ્જેષ્ઠાવરજભ્રાતૃ સુતાભ્યામ તુ કદાચન. મજ્જેષ્ઠાવરજભ્રાતૃ સુતાભ્યામ તુ કદાચન. સ્વાસન્ન સંબંધહીના નોપદેશ્યા હિ યોષિતઃ. સ્વાસન્ન સંબંધહીના નોપદેશ્યા હિ યોષિતઃ. શ્લોક 124. ન સ્પૃષ્ટવ્યાશ્ચ તાઃ ક્વાપી ભાષણીયાશ્ચ તા નહિ. ન સ્પૃષ્ટવ્યાશ્ચ તાઃ ક્વાપી ભાષણીયાશ્ચ તા નહિ. ક્રૌર્યં કાર્યં ન કસ્મિંશ્ચિન્યાસો રક્ષો ન કસ્યચિત. ક્રૌર્યં કાર્યં ન કસ્મિંશ્ચિન્યાસો રક્ષો ન કસ્યચિત. શ્લોક 125. પ્રતિભૂત્વં ન કસ્યાપી કાર્યં ચ વ્યાવહારિકે. પ્રતિભૂત્વં ન કસ્યાપી કાર્યં ચ વ્યાવહારિકે. ભિક્ષયા પદતિક્રમ્યા ન તુ કાર્યમૃણં ક્વચિત. ભિક્ષયા પદતિક્રમ્યા ન તુ કાર્યમૃણં ક્વચિત. શ્લોક 126. સ્વશિષ્યાર્પિત ધાન્યસ્ય કર્તવ્યો વિક્રયો ન ચ. સ્વશિષ્યાર્પિત ધાન્યસ્ય કર્તવ્યો વિક્રયો ન ચ. જીર્ણં દત્વા નવીनं તુ ગ્રાહ્યં તન્નૈષ વિક્રયઃ. જીર્ણં દત્વા નવીनं તુ ગ્રાહ્યં તન્નૈષ વિક્રયઃ. શ્લોક 127. ભાદ્ર શુક્લ ચતુર્થ્યાં ચ કાર્યં વિઘ્નેશ પૂજનમ. ભાદ્ર શુક્લ ચતુર્થ્યાં ચ કાર્યં વિઘ્નેશ પૂજનમ. ઈશ કૃષ્ણ ચતુર્દશ્યાં કાર્યાર્ચા ચ હનુમતઃ.
ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः। श्लोक 128 मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्षा मुमुक्षवः गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्षा मुमुक्षवः। श्लोक 129 यथाधिकारं संस्थाप्य स्वे स्वे धर्मे निजाश्रिताः यथाधिकारं संस्थाप्य स्वे स्वे धर्मे निजाश्रिताः मान्याः सन्तश्च कर्तव्यः सत्शास्त्राभ्यास आदरात् मान्याः सन्तश्च कर्तव्यः सत्शास्त्राभ्यास आदरात्। श्लोक 130 मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनां सेवाकार्या यथाविधि लक्ष्मीनारायणादीनां सेवाकार्या यथाविधि। श्लोक 131 भगवन्मन्दिरं प्राप्तो योन्नार्थी कोऽपि मानवः भगवन्मन्दिरं प्राप्तो योन्नार्थी कोऽपि मानवः आदरात् स तु सम्भाव्यो दानेनान्नस्य शक्तितः आदरात् स तु सम्भाव्यो दानेनान्नस्य शक्तितः। श्लोक 132 संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च प्रवर्तनीया सद्विद्या भुवि यत्सुकृतं महत् प्रवर्तनीया सद्विद्या भुवि यत्सुकृतं महत्। श्लोक 133 अथैतयोस्तु भार्याभ्याम् आज्ञया पत्युरात्मनः अथैतयोस्तु भार्याभ्याम् आज्ञया पत्युरात्मनः कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्य एव हि कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्य एव हि। श्लोक 134 स्वासन्नसम्बन्धहीना नरास्ताभ्यां तु कर्हिचित् स्वासन्नसम्बन्धहीना नरास्ताभ्यां तु कर्हिचित् न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शं मुखं न च न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शं मुखं न च। श्लोक 135 गृहाख्याश्रमिणो ये स्युः पुरुषा मदुपाश्रिताः गृहाख्याश्रमिणो ये स्युः पुरुषा मदुपाश्रिताः स्वासन्नसम्बन्धहीना न स्पृश्या विधवाश्च तैः स्वासन्नसम्बन्धहीना न स्पृश्या विधवाश्च तैः। श्लोक 136 मात्रा स्वस्रा दुहित्रा वा विजनेतु वयस्थया मात्रा स्वस्रा दुहित्रा वा विजनेतु वयस्थया अनापदी न तैस्थेयं कार्यं दानं न योषितः अनापदी न तैस्थेयं कार्यं दानं न योषितः। श्लोक 137 प्रसंगो व्यवहारेण यस्या केनापि भूपतेः प्रसंगो व्यवहारेण यस्या केनापि भूपतेः भवेत्तस्या स्त्रिया कार्य प्रसंगो नैव सर्वथा भवेत्तस्या स्त्रिया कार्य प्रसंगो नैव सर्वथा। श्लोक 138 अन्नाद्यै शक्तितोऽभ्यर्च्यो यतिथिस्तैर्गृहागतः अन्नाद्यै शक्तितोऽभ्यर्च्यो यतिथिस्तैर्गृहागतः दैवं पितरं यथाशक्ति कर्तव्यं च यथोचितं दैवं पितरं यथाशक्ति कर्तव्यं च यथोचितं। श्लोक 139 यावज्जीवं च शुश्रूषा कार्या मातुः पितुर्गुरोः यावज्जीवं च शुश्रूषा कार्या मातुः पितुर्गुरोः रोगार्तस्य मनुष्यस्य यथाशक्ति च मामकैः रोगार्तस्य मनुष्यस्य यथाशक्ति च मामकैः। श्लोक 140 यथाशक्त्युद्यमः कार्यो निजवर्णाश्रमोचितः यथाशक्त्युद्यमः कार्यो निजवर्णाश्रमोचितः मुष्कच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः मुष्कच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः। श्लोक 141 यथाशक्ति यथा कालं संग्रहोन्न धनस्य तैः
यथाशक्ति यथा कालं संग्रहोन्न धनस्य तैः यावद्व्ययं च कर्तव्य पशुमद्भिस्तृणस्य च यावद्व्ययं च कर्तव्य पशुमद्भिस्तृणस्य च। શ્લોક 142 ગવાદીનાં પશૂનાં ચ તૃણતોયાદિભિર્યદિ ગવાદીનાં પશૂનાં ચ તૃણતોયાદિભિર્યદિ સંભાવनं ભવેत् સ્વેન રક્ષાસ્તે તર્હિ નાન્યથા સંભાવनं ભવેत् સ્વેન રક્ષાસ્તે તર્હિ નાન્યથા। શ્લોક 143 સસાક્ષમંતરાલેખં પુત્રમિત્રાદિનાપિ ચ સસાક્ષમંતરાલેખં પુત્રમિત્રાદિનાપિ ચ ભુવિત્તદાનાદાનાભ્યાં વ્યવહાર્યં ન કર્હિચિત ભુવિત્તદાનાદાનાભ્યાં વ્યવહાર્યં ન કર્હિચિત। શ્લોક 144 કાર્યે વૈવાહિકે સ્વસ્યાન્યસ્ય વાર્પ્યધનસ્ય તુ કાર્યે વૈવાહિકે સ્વસ્યાન્યસ્ય વાર્પ્યધનસ્ય તુ ભાષાબંધો ન કર્તવ્ય સસાક્ષ્યં લેખમંતરા ભાષાબંધો ન કર્તવ્ય સસાક્ષ્યં લેખમંતરા। શ્લોક 145 આયદ્રવ્યાનુસારેણ વ્યયઃ કાર્યો હિ સર્વદા આયદ્રવ્યાનુસારેણ વ્યયઃ કાર્યો હિ સર્વદા અન્યથા તો મહદ્દુઃખં ભવેદિત્યવધાર્યતામ અન્યથા તો મહદ્દુઃખં ભવેદિત્યવધાર્યતામ। શ્લોક 146 દ્રવ્યસ્યાયો ભવેદ્યાવાન વ્યયો વા વ્યવહારિકે દ્રવ્યસ્યાયો ભવેદ્યાવાન વ્યયો વા વ્યવહારિકે તૌ સંસ્મૃત્ય સ્વયં લેખ્યો સ્વક્ષરૈઃ પ્રતિવાસરમ તૌ સંસ્મૃત્ય સ્વયં લેખ્યો સ્વક્ષરૈઃ પ્રતિવાસરમ। શ્લોક 147 નિજવૃત્યુદ્યમ પ્રાપ્ત ધન ધાન્યાદિતશ્ચ તૈઃ નિજવૃત્યુદ્યમ પ્રાપ્ત ધન ધાન્યાદિતશ્ચ તૈઃ અર્પ્યો દશાંશઃ કૃષ્ણાય વિંશોષસ્ત્વિહ દુર્બલૈઃ અર્પ્યો દશાંશઃ કૃષ્ણાય વિંશોષસ્ત્વિહ દુર્બલૈઃ। શ્લોક 148 એકાદશી મુખાનાં ચ વ્રતાનાં નિજશક્તિતઃ એકાદશી મુખાનાં ચ વ્રતાનાં નિજશક્તિતઃ ઉદ્યાપनं યથાશાસ્ત્રં કર્તવ્યં ચિંતિતાર્થદમ ઉદ્યાપनं યથાશાસ્ત્રં કર્તવ્યં ચિંતિતાર્થદમ। શ્લોક 149 કર્તવ્યં કારણીયં વા શ્રાવણે માસી સર્વથા કર્તવ્યં કારણીયં વા શ્રાવણે માસી સર્વથા બિલ્વપત્રાદિભિઃ પ્રીત્યા શ્રી મહાદેવ પૂજનમ બિલ્વપત્રાદિભિઃ પ્રીત્યા શ્રી મહાદેવ પૂજનમ। શ્લોક 150 સ્વાચાર્યાન્ન ઋણં ગ્રાહ્યં શ્રીકૃષ્ણસ્ય ચ મંદિરાત સ્વાચાર્યાન્ન ઋણં ગ્રાહ્યં શ્રીકૃષ્ણસ્ય ચ મંદિરાત તાભ્યાં સ્વવ્યવહારાર્થં પાત્રભૂષાં શુકાદિ ચ તાભ્યાં સ્વવ્યવહારાર્થં પાત્રભૂષાં શુકાદિ ચ। શ્લોક 151 શ્રીકૃષ્ણ ગુરુ સાધૂનાં દર્શનાર્થં ગતો પથિ શ્રીકૃષ્ણ ગુરુ સાધૂનાં દર્શનાર્થં ગતો પથિ તત્સ્થાનેષુ ચ ન ગ્રાહ્યં પરાન્નં નિજ પુણ્યરુત તત્સ્થાનેષુ ચ ન ગ્રાહ્યં પરાન્નં નિજ પુણ્યરુત। શ્લોક 152 પ્રતિજ્ઞાતં ધનમ દેયં યत् સ્યાત્ તત્કર્મકારિણે પ્રતિજ્ઞાતં ધનમ દેયં યत् સ્યાત્ તત્કર્મકારિણે ન ગોપ્યં ઋણશુદ્ધ્યાદિ વ્યવહાર્યં ન દુર્જનૈઃ ન ગોપ્યં ઋણશુદ્ધ્યાદિ વ્યવહાર્યં ન દુર્જનૈઃ। શ્લોક 153 દુષ્કાલસ્ય રિપૂણાં વા નૃપસ્યોપદ્રવેણ વા દુષ્કાલસ્ય રિપૂણાં વા નૃપસ્યોપદ્રવેણ વા લજ્જાધન પ્રાણનાશ પ્રાપ્ત સ્યાદ્ યત્ર સર્વથા લજ્જાધન પ્રાણનાશ પ્રાપ્ત સ્યાદ્ યત્ર સર્વથા। શ્લોક 154 મૂલદેશોપી સસ્વેષાં સદ્ય એવ વિચક્ષણૈઃ મૂલદેશોપી સસ્વેષાં સદ્ય એવ વિચક્ષણૈઃ ત્યાજ્યો મદાશ્રિતૈસ્થેયં ગત્વા દેશાંતરં સુખમ ત્યાજ્યો મદાશ્રિતૈસ્થેયં ગત્વા દેશાંતરં સુખમ। શ્લોક 155
आढ्यैस्तु गृहिभिः कार्या अहिंसा वैष्णवा मखाः आढ्यैस्तु गृहिभिः कार्या अहिंसा वैष्णवा मखाः तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः। श्लोक 156। महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च देयानि पात्रविप्रेभ्यो दानानि विविधानि च। श्लोक 157। मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिलाः मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिलाः प्रजास्वाः पुत्रवत्पाल्या धर्मस्थाप्यो धरातले प्रजास्वाः पुत्रवत्पाल्या धर्मस्थाप्यो धरातले। श्लोक 158। राज्यांगोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा राज्यांगोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः। श्लोक 159। सभर्तृकाभिर्नारीभिः सेव्य स्वपतिरीशवत् सभर्तृकाभिर्नारीभिः सेव्य स्वपतिरीशवत् अंधो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वचः अंधो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वचः। श्लोक 160। रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु प्रसंगो नैव कर्तव्यस्ताभिः साहजिकोऽपि च प्रसंगो नैव कर्तव्यस्ताभिः साहजिकोऽपि च। श्लोक 161। नरेक्षनाभ्युरुकूचा नुत्तरीया च नो भवेत् नरेक्षनाभ्युरुकूचा नुत्तरीया च नो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी। श्लोक 162। भूषासदं शुकधृति परगेहोपवेशनं भूषासदं शुकधृति परगेहोपवेशनं त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते। श्लोक 163। विधवाभिस्तु योषाभिः सेव्य पतिधिया हरिः विधवाभिस्तु योषाभिः सेव्य पतिधिया हरिः आज्ञायां पितृपुत्रादेर्भृत्यं स्वातन्त्र्यतो न तु आज्ञायां पितृपुत्रादेर्भृत्यं स्वातन्त्र्यतो न तु। श्लोक 164। स्वासन्न संबंधहीना नरा स्पृश्या न कर्हिचित् स्वासन्न संबंधहीना नरा स्पृश्या न कर्हिचित् तरुणैस्तैश्च तारुण्ये भाष्यं नावश्यकं विना तरुणैस्तैश्च तारुण्ये भाष्यं नावश्यकं विना। श्लोक 165। स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे। श्लोक 166। विद्यानासन्न संबंधात् ताभिपाठ्या न कापि नु विद्यानासन्न संबंधात् ताभिपाठ्या न कापि नु व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा। श्लोक 167। धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् देयं ताभिर्न तत्क्वापि देयं चेदधिकं तदा देयं ताभिर्न तत्क्वापि देयं चेदधिकं तदा। श्लोक 168। कार्यश्च स्वकृदाहारस्ताभिः स्वापस्तु भूतले कार्यश्च स्वकृदाहारस्ताभिः स्वापस्तु भूतले मैथुनासक्तयोर्वीक्षा क्वापि कार्या न देहिनोः मैथुनासक्तयोर्वीक्षा क्वापि कार्या न देहिनोः। श्लोक 169। वेषो न धार्यस्ताभिश्च सुवासिन्या स्त्रियास्तथा
वेषो न धार्यस्ताभिश्च सुवासिन्या स्त्रियास्तथा न्यासिन्या वितरागाया विकृतश्च न कर्हिचित् न्यासिन्या वितरागाया विकृतश्च न कर्हिचित्। श्लोक 170। संगो न गर्भपातिन्या स्पर्शः कार्यश्च योषितः संगो न गर्भपातिन्या स्पर्शः कार्यश्च योषितः शृंगारवार्ता न नृणां कार्याश्रव्या न वै क्वचित् शृंगारवार्ता न नृणां कार्याश्रव्या न वै क्वचित्। श्लोक 171। निज संबंधिभिरपि तारुण्ये तरुणै नरैः निज संबंधिभिरपि तारुण्ये तरुणै नरैः साकं रहसि न स्थेयं ताभिरापदमन्तरा साकं रहसि न स्थेयं ताभिरापदमन्तरा। श्लोक 172। न होलाखेलनं कार्यं न भूषादेश्च धारणं न होलाखेलनं कार्यं न भूषादेश्च धारणं न धातुसूत्रयुक्सूक्ष्म वस्त्रादेरपि कर्हिचित् न धातुसूत्रयुक्सूक्ष्म वस्त्रादेरपि कर्हिचित्। श्लोक 173। सध्वा विधवाभिश्च न स्नातव्यं निरम्बरम् सध्वा विधवाभिश्च न स्नातव्यं निरम्बरम् स्वरजो दर्शनं स्त्रीभिर्गोपनीयं न सर्वथा स्वरजो दर्शनं स्त्रीभिर्गोपनीयं न सर्वथा। श्लोक 174। मनुष्यं चांशुकादीनि नारी क्वापि रजस्वला मनुष्यं चांशुकादीनि नारी क्वापि रजस्वला दिनत्रयं स्पृशेन्नैव स्नात्वा तुर्येन्निसा स्पृशेत् दिनत्रयं स्पृशेन्नैव स्नात्वा तुर्येन्निसा स्पृशेत्। श्लोक 175। नैष्ठिकव्रतवन्तो ये वर्णिनो मदुपाश्रयाः नैष्ठिकव्रतवन्तो ये वर्णिनो मदुपाश्रयाः तैस्पृश्या न स्त्रियो भाष्या न च वीक्षाश्च ता धिया तैस्पृश्या न स्त्रियो भाष्या न च वीक्षाश्च ता धिया। श्लोक 176। तासां वार्ता न कर्तव्या न श्रव्याश्च कदाचन तासां वार्ता न कर्तव्या न श्रव्याश्च कदाचन तत्पादचारस्थानेषु न च स्नानादिका क्रियाः तत्पादचारस्थानेषु न च स्नानादिका क्रियाः। श्लोक 177। देवता प्रतिमां हित्वा लेख्या काष्ठादिजापि वा देवता प्रतिमां हित्वा लेख्या काष्ठादिजापि वा न योषित प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकम् न योषित प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकम्। श्लोक 178। न स्त्री प्रतिकृति कार्या न स्पृश्यं योषितोंशुकम् न स्त्री प्रतिकृति कार्या न स्पृश्यं योषितोंशुकम् न वीक्षं मैथुन परं प्राणिमात्रं च तैर्धिया न वीक्षं मैथुन परं प्राणिमात्रं च तैर्धिया। श्लोक 179। न स्पृश्यो नेक्षणीयश्च नारीवेषधर पुमान् न स्पृश्यो नेक्षणीयश्च नारीवेषधर पुमान् न कार्यं स्त्री समुद्दिश्य भगवद्गुणकीर्तनं न कार्यं स्त्री समुद्दिश्य भगवद्गुणकीर्तनं। श्लोक 180। ब्रह्मचर्य व्रत त्याग परम वाक्यं गुरोरपि ब्रह्मचर्य व्रत त्याग परम वाक्यं गुरोरपि तैर्न मान्यं सदा स्थेयं धीरैस्तुष्टैर्मानिभिः तैर्न मान्यं सदा स्थेयं धीरैस्तुष्टैर्मानिभिः। श्लोक 181। स्वातिनैकट्यमायान्ति प्रसभं वनिता तुया स्वातिनैकट्यमायान्ति प्रसभं वनिता तुया निवारणीया साभास्य तिरस्कृत्यापि वा द्रुतं निवारणीया साभास्य तिरस्कृत्यापि वा द्रुतं। श्लोक 182। प्राणापद्युपपन्नायां स्त्रीणां स्वेषां च वा क्वचित् प्राणापद्युपपन्नायां स्त्रीणां स्वेषां च वा क्वचित् तदा स्पृष्ट्वापि तद्रक्षा कार्या सम्भास्यताश्च वा तदा स्पृष्ट्वापि तद्रक्षा कार्या सम्भास्यताश्च वा। श्लोक 183। तैलाभ्यंगो न कर्तव्यो न धार्यं चायुधं तथा तैलाभ्यंगो न कर्तव्यो न धार्यं चायुधं तथा वेषो न विकृतो धार्यो जेतव्या रसना च तैः वेषो न विकृतो धार्यो जेतव्या रसना च तैः।
શ્લોક 184 પરિવેષણ કર્ત્રી સ્યાत् યત્ર સ્ત્રી વિપ્રવેશમની પરિવેષણ કર્ત્રી સ્યાत् યત્ર સ્ત્રી વિપ્રવેશમની ન ગમ્યમ તત્ર ભિક્ષાર્થમ ગંતવ્યમિતરત્ર તુ ન ગમ્યમ તત્ર ભિક્ષાર્થમ ગંતવ્યમિતરત્ર તુ શ્લોક 185 અભ્યાસો વેદશાસ્ત્રાણામ કાર્યશ્ચ ગુરુસેવનમ અભ્યાસો વેદશાસ્ત્રાણામ કાર્યશ્ચ ગુરુસેવનમ વર્જ્ય સ્ત્રીણામિ વસ્ત્રેણ પુંસાં સંગશ્ચ તૈઃ સદા વર્જ્ય સ્ત્રીણામિ વસ્ત્રેણ પુંસાં સંગશ્ચ તૈઃ સદા શ્લોક 186 ચર્મવારી નવૈપેયમ જાત્યા વિપ્રેણ કેનચિત ચર્મવારી નવૈપેયમ જાત્યા વિપ્રેણ કેનચિત પલાંડુલશુ નાદ્યમ ચ તેન ભક્ષમ ન સર્વથા પલાંડુલશુ નાદ્યમ ચ તેન ભક્ષમ ન સર્વથા શ્લોક 187 સ્નાનમ સંધ્યામ ચ ગાયત્રી જપમ શ્રી વિષ્ણુ પૂજનમ સ્નાનમ સંધ્યામ ચ ગાયત્રી જપમ શ્રી વિષ્ણુ પૂજનમ અકૃત્વા વૈશ્વદેવમ ચ કર્તવ્યમ નૈવ ભોજનમ અકૃત્વા વૈશ્વદેવમ ચ કર્તવ્યમ નૈવ ભોજનમ શ્લોક 188 સાધવો યેથ તૈઃ સર્વૈર્નૈષ્ઠિક બ્રહ્મચારીવત સાધવો યેથ તૈઃ સર્વૈર્નૈષ્ઠિક બ્રહ્મચારીવત સ્ત્રીસ્ત્રૈણ સંગાદિવર્જ્યમ જેતવ્યાશ્ચાંતરારયઃ સ્ત્રીસ્ત્રૈણ સંગાદિવર્જ્યમ જેતવ્યાશ્ચાંતરારયઃ શ્લોક 189 સર્વેન્દ્રિયાણિ જેયાનિ રસનાતુ વિશેષતઃ સર્વેન્દ્રિયાણિ જેયાનિ રસનાતુ વિશેષતઃ ન દ્રવ્ય સંગ્રહ કાર્ય કારણીયો ન કેનચિત ન દ્રવ્ય સંગ્રહ કાર્ય કારણીયો ન કેનચિત શ્લોક 190 ન્યાસો રક્ષો ન કસ્યાપી ધૈર્યમ ત્યાજ્યમ ન કરહિચિત ન્યાસો રક્ષો ન કસ્યાપી ધૈર્યમ ત્યાજ્યમ ન કરહિચિત ન પ્રવેશયિતવ્યા ચ સ્વાવાસે સ્ત્રી કદાચન ન પ્રવેશયિતવ્યા ચ સ્વાવાસે સ્ત્રી કદાચન શ્લોક 191 ન ચ સંગમ વિના રાત્રૌ ચલિતવ્ય મનાપદી ન ચ સંગમ વિના રાત્રૌ ચલિતવ્ય મનાપદી એકાકીભીર્ન ગંતવ્યમ તથા ક્વાપી વિના પદમ એકાકીભીર્ન ગંતવ્યમ તથા ક્વાપી વિના પદમ શ્લોક 192 અનર્ઘ્યમ ચિત્રિતમ વાસ કુસુમ્ભાદ્યશ્ચ રંજિતમ અનર્ઘ્યમ ચિત્રિતમ વાસ કુસુમ્ભાદ્યશ્ચ રંજિતમ ન ધાર્યમ ચ મહાવસ્ત્રમ પ્રાપ્તમન્યે છયાપિ તત ન ધાર્યમ ચ મહાવસ્ત્રમ પ્રાપ્તમન્યે છયાપિ તત શ્લોક 193 ભિક્ષામ સભામ વિના નૈવ ગંતવ્યમ ગૃહિણો ગૃહમ ભિક્ષામ સભામ વિના નૈવ ગંતવ્યમ ગૃહિણો ગૃહમ વ્યર્થકાલો ન નેતવ્યો ભક્તિમ ભગવતો વિના વ્યર્થકાલો ન નેતવ્યો ભક્તિમ ભગવતો વિના શ્લોક 194 પુમાનેવ ભવેદ્યત્ર પક્વાન્ન પરિવેષણ પુમાનેવ ભવેદ્યત્ર પક્વાન્ન પરિવેષણ ઈક્ષણાદિ ભવેન્નૈવ યત્ર સ્ત્રીણામ ચ સર્વથા ઈક્ષણાદિ ભવેન્નૈવ યત્ર સ્ત્રીણામ ચ સર્વથા શ્લોક 195 તત્ર ગૃહી ગૃહે ભોક્તુમ ગંતવ્યમ સાધુભીર્મમ તત્ર ગૃહી ગૃહે ભોક્તુમ ગંતવ્યમ સાધુભીર્મમ અન્યથા માન્નમર્થિત્વા પાકઃ કાર્ય સ્વયં ચ તૈઃ અન્યથા માન્નમર્થિત્વા પાકઃ કાર્ય સ્વયં ચ તૈઃ શ્લોક 196 આર્ષભો ભરતઃ પૂર્વં જડ વિપ્રો યથા ભુવિ આર્ષભો ભરતઃ પૂર્વં જડ વિપ્રો યથા ભુવિ અવર્તતાત્ર પરમહંસૈર્વૃત્યં તથૈવ તૈઃ અવર્તતાત્ર પરમહંસૈર્વૃત્યં તથૈવ તૈઃ શ્લોક 196 આર્ષભો ભરતઃ પૂર્વં જડ વિપ્રો યથા ભુવિ આર્ષભો ભરતઃ પૂર્વં જડ વિપ્રો યથા ભુવિ અવર્તતાત્ર પરમહંસૈર્વૃત્યં તથૈવ તૈઃ અવર્તતાત્ર પરમહંસૈર્વૃત્યં તથૈવ તૈઃ શ્લોક 198 સંસ્કારેષુ ન ભોક્તવ્યં ગર્ભાધાન મુખેષુ તૈઃ
संस्कारेषु न भोक्तव्यं गर्भाधानमुखेषु तैः प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके। श्लोक 199। दिवास्वापो न कर्तव्यो रोगाद्यापदमन्तरा दिवास्वापो न कर्तव्यो रोगाद्यापदमन्तरा ग्राम्यवार्ता न कार्या च न श्रव्या बुद्धिपूर्वकम् ग्राम्यवार्ता न कार्या च न श्रव्या बुद्धिपूर्वकम्। श्लोक 200। स्वप्यं न तैश्च खट्वायां विना रोगादिमापदम् स्वप्यं न तैश्च खट्वायां विना रोगादिमापदम् निच्छद्मवर्तितव्यं च साधूनामग्रतः सदा निच्छद्मवर्तितव्यं च साधूनामग्रतः सदा। श्लोक 201। गालिदानं ताडनं च कृतं कोमतिभिर्जनैः गालिदानं ताडनं च कृतं कोमतिभिर्जनैः क्षन्तव्यमेव सर्वेषां चिन्तनीयं हितं च तैः क्षन्तव्यमेव सर्वेषां चिन्तनीयं हितं च तैः। श्लोक 202। दूतकर्म न कर्तव्यं पैशुनं चारकर्म च दूतकर्म न कर्तव्यं पैशुनं चारकर्म च देहे हन्ता च ममता न कार्या स्वजनादिषु देहे हन्ता च ममता न कार्या स्वजनादिषु।